నంది కాడున్నాయి చూడుకోమ్మా పెడతారు నందికి దాంట్లో ఎక్కువ బండి ऋषं देवायक्षं वृत्तं वेदयक्षमे आध्योदं देवोऽग्नो अर्णान् देवताभ्यो जनतः ये यज्ञं कृतं वृक्षाय अभोज्ञाय पितः पिता यज्ञं साधनं वेदं युद्धं अर्घ्यं पक्ष्यं देवेऽर्घयनं देवार्घ्यमतस्य वराञ्जते भवतो देताः अर्घ्यं देवेनः युद्धं देतो भवेदिति युद्धं शिवमुख्यः मुखोद्धान दत्तं देव भव युद्धं देकन्दा युद्धं ఆయన నీ బిడ్డగా అనుకొని స్నానం చేపి नमस्ते देवतार्घ्यं देवार्घ्यं देवतार्घ्यं युद्धं युद्धं जपेन्द्रवे युद्धं भवे युद्धं विवेके दण्डस्ताञ्जदेवेने परिध्यानस्य युद्धं रसन्दतेन युद्धं विवेकोरस्यः अलोभानसाय देवतार्घ्यतिवेञ्जनान् भजतो ओम नमस्ते नमस्ते कन्यदेव महादेवाय युद्धाय वेदाय ज्ञानेवाय ओम चालाय कालाय युद्धाय नीलकण्ठाय नीलकण्ठाय स्नायः कृतं फलिकेय सदाशिवाय सुन्दरे नमस्कार ओम प्रभुं देवार्घ्यं देवार्घ्यं वन्दे देवार्घ्यते ओम देवा अर्चकं देवनाभ्योऽन्यवधूयज्ञः ओम नमः शिवाय देवार्घ्यं देवाभ्यं ओम नमः ओम भवनेज्ञाने वज्ञं ब्रह्मं देवोऽन्यः ओम नमो विद्यं वेदा यत्तं योगपुत्रयोन्यः ओम देवाभ्यमे भवन्तीर्नः ओम नमो युद्धाय ज्ञान अजयन्यः ओम बुद्धिज्ञः ज्ञानज्ञाने नमः अभ्यन्ते ज्ञानाय ओम देवाय ओम देवान्यतनाय ఎప్పుడు అమ్మవారు देवा अत्यन्तः అట్టుకోదగిన బాగా देवाभ्यो नमः देवाभ्यजे शिवं ज्ञानाय
अनन्ताय रम्याय रमणन्ताय रमण्याः अलोकानाय रमणोत्तम्याः युवमुत्तमेयाः परमन्तवेद्याय नमः ॐ देवालक्ष्म्या नमः देवार्चते इन्द्रास्यां देवनाभ्यां नमो తనీగా కట్లో పెట్టుకోండి देवताभ्ये इन्द्रानस्य देवनाभ्ये इन्द्रमास्याते देवताभ्यस्य ॐ नमो भगवते इन्द्राय नमः ॐ रुद्रस्तन्यः ॐ नीलकण्ठधारणाय नमोनित्याय कन्यास्य नमोनित्याय ॐ वैश्यस्य नमोनित्याय विंशत्यायः नमो चायकाः नमोनित्यायस्याः नमो नमो पादयस्याः नमोनाख्यदेवेन तीव्रवस्याय नमो शब्दिनोत्याय ॐ नमो ज्ञातारस्याय ॐ नमो ज्ञमेनाताय ॐ नमो विद्यन्ते नीलकण्ठेन नीलकण्ठनीलायस्य नमोनमन्त्राय दीनारकोडी ॐ ज्येष्ठराज ब्रह्मणादज देवनाथज ॐ बुद्धाय देवताभ्योऽन्यः अभ्यन्तवेन्द्रः नित्यं लोकभ्यं श्रवणार्थतेन्द्रायः लोकभ्यं इंद्रानस्य देवराभ्योन्नतमायतो ओम नमो देवा सत्यं सत्यं विज्ञानाय नमो जन्मयेय नमो नमो नित्यं अगम्यदेशाय ओम नमो कृत्यस्तनिन्याय ओम दृष्टान्यनिकेय ओम भारत्यानाय ओम ओम दिगन्नत्यानाय नमः नित्याय ओम सुधालक्षत्वानाय ओम देवादतेन्द्राय सुरक्षत्राय नित्याय नमो नित्याय ओम नमो देवनाथते इंद्रामस्यत्राय देवनाथरविन्दाय कुलकण्ठताय नित्याय ओम नमो भक्त्याय ओम गिरीशाय ओम निवृत्तिच्छायाः ओम चित्ताय ज्ञातिवेदाय ओम नित्यानन्दनित्यायाः नमो नित्याय भूतभक्त्यायाः ओम भीमनित्याय चतुर्मन्त्याय दूरेत्याय हनुमन्ताय जन्मन्ताय नित्याय जवलक्ष्याय हरितं जलिवेन्द्राय भवनीदाय नमः ओम काञ्चभ्योऽन्यहत्यायाः नगरंश्चाय नारायणः ओम नमो ततवेन्द्रनित्याय देवार्चतेन्द्राय नित्याय मदेन्द्रहत्याय देव आद्यं श्रवणन्ताय नाथाय
देवराज्योन्यमज्जाय देवराज्यानन्दाय देवराज्यानन्दाय ओम चतुर्वेदोनित्याय ओम भगवन्देवाय नमः ओम भूतविषाय नमः देवनन्दाय नित्याय ओम नमः शिवाय नित्याय ओम सराय नित्याय
ಓಂ ನಮಃ ಶಿವಾಯ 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 ಇಂದ್ರತ್ತಮೇ ಸಂತತ್ತಮೇ ಓಂ ನಮಃ ಶಿವಾಯ ಪ್ರಂತತ್ತಮೇ ಧಾತ್ಯಮೇ ಧಾತ್ಯಮೇ ರಾಜ್ಯ